नारसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेवः स्तम्भजच्चोग्रलोचनः रौद्रः सर्वाद्भुतः श्रीमान् योगानन्दस्त्रिविक्रमः हरिः कोलाहलचक्री विजयो जयवर्धनः पञ्चानन परब्रह्म चागुरो घोरविक्रमः ज्वलन्मुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्षः सहस्राक्षो दुर्निरीक्षः प्रतापनः महादंष्ट्रायुधप्राज्ञ चण्डकोऽपि सदाशिवः हिरण्यकशिपुध्वंसी दैत्यदानवभञ्जनः गुणभद्रो महाभद्रो बलभद्रः सुभद्रकः करालो विकरालश्च विकर्ता सर्वकर्तुकः शिंशुमारस्त्रिलोकात्मा ईशः सर्वेश्वरो विभुः भैरवाडम्बरो दिव्यश्चाच्युतः कविमाधवः अधोक्षजोक्षरः सर्वो वनमाली वरप्रदः विश्वम्भरोद्भुतो भव्यः श्रीविष्णुः पुरुषोत्तमः अनघास्त्रो नखास्त्रश्च सूर्यज्योतिः सुरेश्वरः सहस्रबाहुः सर्वज्ञः सर्वसिद्धिप्रदायकः वज्रदंष्टो वज्रनखो महानन्दः परन्तपः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविदारणः सर्वतन्त्रात्मको व्यक्तः सुव्यक्तो भक्तवत्सलः वैशाखशुक्लभूतोक्तः शरणागतवत्सलः उदारकीर्तिः पुण्यात्मा महात्मा चण्डविक्रमः वेदत्रयप्रपूज्यश्च भगवान् परमेश्वरः श्रीवत्साङ्कः श्रीनिवासो जगद्व्यापी जगन्मयः जगत्पालो जगन्नाथो महाकायो द्विरूपभृत् परमात्मा परं ज्योतिर्निर्गुणश्च केसरी परतत्त्वं परं धाम सच्चिदानन्दविग्रहः लक्ष्मीनृसिंहः सर्वात्मा धीरः प्रह्लादपालकः इदं लक्ष्मीनृसिंहस्य नाम्नामष्टोत्तरं शतं त्रिसन्ध्यं यः पठेद्भक्त्या सर्वाभीष्टमवाप्नुयात् इति श्रीनृसिंहभोजाकल्पे श्री लक्ष्मीनृसिंहाष्टोत्तरशतनामस्तोत्रम्।